श्रीमन्नारायणो विजयते। अथ श्रीमद्भागवतमहापुराणे रासपञ्चाध्यायान्तर्गते प्रथमः। श्रीशुक उवाच। भगवानपि तारात्रिः शरदोत्फुल्लमल्लिकाः वीक्ष्यरन्तुं मनश्चक्रे योगमायामुपाश्रितः। तदोडुराजः ककुभः करैर्मुखं प्राच्या विलिम्पन्नरुणेन शन्तमैः सचर्षणीनामुदगाच्छुचोमृजन् प्रियः प्रियाया इव दीर्घदर्शनः। दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौ कलं वामदृशां मनोहरं। निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसाः आजग्मुरन्योन्यमलक्षितोद्यमाः स यत्र कान्तो जवलोलकुण्डलाः। दुहन्त्योऽभिययुः काश्चिद्दोहं हित्वा समुत्सुकाः पयोधिश्रित्य संयावमनुद्वास्यापराययुः। परिवेशयन्त्यस्तद्हित्वा पाजयन्त्यः शिशून् पयः शुश्रूषन्त्यः पतीन् काश्चिदश्नन्त्योपास्य भोजनं। लिम्पन्त्यः प्रमृजन्त्योऽन्या अंजन्त्यः काश्च लोचने व्यत्यस्तवस्त्राभरणाः काश्चित् कृष्णान्तिकं ययुः। ता वार्यमाणाः पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृतात्मानो न न्यवर्तन्त मोहिताः। अन्तर्गृहगताः काश्चित् गोप्यो लब्धविनिर्गमाः कृष्णं तद्भावनायुक्ता दध्युर्मीलितलोचनाः। दुस्सहप्रेष्ठविरह तीव्रतापधुताशुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः। तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः जगुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः। राजोवाच। कृष्णं विदुः परं कान्तं न तु ब्रह्म तया मुने गुणप्रवाहो परमस्तासां गुणधियां कथम्। श्रीशुक उवाच। उक्तं पुरस्तादेतत्ते चैद्यः सिद्धिं यथा गतः द्विषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः। नृणां नृःश्रेयसार्थाय व्यक्तिर्भगवतो नृप अव्ययस्याप्रमेयस्य निर्गुणस्य गुणात्मनः। कामं क्रोधं भयं स्नेहमैक्यं सौहृदमेव च नित्यं हरौ विदधतो यान्ति तन्मयतां हिते। न चैवं विस्मयः कार्यो भवता भगवत्यजे योगेश्वरेश्वरे कृष्णे यत एतद्विमुच्यते। तादृष्ट्वान्तिकमायाता भगवान् व्रजयोषितः अवदद्वदतां श्रेष्ठो वाचः पेशैर्विमोहयन्। श्रीभगवानुवाच। स्वागतं वो महाभागाः प्रियं किङ्करवाणिवः व्रजस्यानामयं कच्चिद्ब्रूतागमनकारणं। रजन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियातव्रजग्नेः स्थेयं स्त्रीभिः सुमध्यमाः। मातरः पितरः पुत्रा भ्रातरः पतयश्च वः विचिन्वन्ति ह्यपश्यन्तो मा क्रीड्वं बन्धुसाध्वसं। दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुनानीललीलैजतरुपल्लवशोभितं। तद्यातमाचिरङ्गोष्ठं शुश्रूषध्वं पतीन् सतीः क्रन्दन्ति वत्सा बालाश्च तान् पाययत दुह्यत। अथवा मदभिस्नेहाद् भवत्योऽयं धृताशयाः आगता ह्युपपन्नं वः प्रीयन्ते मयिजं तवः। भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण्यः प्रजानां चानुपोषणं। दुःशीलो दुर्भगो वृद्धो जडो रोग्यधनोऽपि वा पतिः स्त्रीभिर्न हातव्यो लोकेप्सुभिरपातकी।
अस्वर्ग्यमयशस्यं च फल्गुकृच्छ्रं भयावहं जुगुप्सितं च सर्वत्र औपपत्यङ्कुलस्त्रियाः श्रवणाद्दर्शनाध्यानान्मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहान्। श्रीशुक उवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितं विषण्णा भग्नसङ्कल्पाश्चिन्तामापुर्दुरत्ययां कृत्वा मुखान्यवशुचः श्वसनेन शुष्यद्बिम्बाधराणि चरणेन भुवं लिखन्त्यः अस्त्रैरुपात्तमशिभिः कुचकुङ्कुमानि तस्थुर्मृजन्त्य उरुदुःखभरा स्म तूष्णीं पृष्ठं प्रियेतरमिव प्रतिभाषमाणं कृष्णं तदर्थविनिवर्तितसर्वकामाः नेत्रे विमृज्य रुदितोपहते स्म किञ्चित् संरम्भगद्गदगिरोब्रुवतानुरक्ताः गोप्य ऊचुः मयेवं विभोर्हति भवान् गदितुं नृशंसं संत्यज्य सर्वविषयांस्तव पादमूलं भक्ता भजस्व दुरवग्रहमात्यजास्मां देवो यथादिपुरुषो भजते मुमुक्षून् यत्पत्यपत्यसुहृदामनुवृत्तिरङ्गस्त्रीणां स्वधर्म इति धर्मविदात्वयोक्तम् अस्त्येवमेतदुपदेशपदे त्वयीशे प्रेष्ठो भवांस्तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि रतिं कुशलाः स्व आत्मन्नित्यप्रिये पतिसुतादिभिरार्तिदैः किं तन्नः प्रसीद परमेश्वर मास्म छिन्द्या आशां भृतां त्वयि चिरादरविन्दनेत्र चित्तं सुखेन भवतापहृतं गृहेषु यन्निर्विशत्युतकरावपि गृह्यकृत्ये पादौ पदं न चलतस्तव पादमूलाद् यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वदधरामृतपूरकेण हासावलोककलगीतजहृच्छयाग्निं नो चेद्वयं विरहजाग्न्युपयुक्तदेहा ध्यानेन यामपदयोः पदवीं सखेते यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्म तत्प्रभृतिनान्यसमक्षमङ्गस्थातुं त्वयाभिरमितावत पारयामः श्रीर्यत्पदाम्बुजरजश्चकमे तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्यजुष्टं यस्याः स्ववीक्षणकृतेऽन्यसुरप्रयासस्तद्वद्वयं च तव पादरजः प्रपन्नाः तन्नः प्रसीद वृजिनार्दन तेङ्घ्रिमूलं प्राप्ता विसृज्य वसतिस्त्वदुपासनाशाः त्वत्सुन्दरस्मितनिरीक्षणतीव्रकाम तप्तात्मनां पुरुषभूषणदेहि दास्यम् वीक्ष्यालकावृतमुखं तव कुण्डलश्रीगण्डस्थलाधरसुधं हसितावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियैकरमणं च भवामदास्यः कास्त्र्यङ्गते कलपदायतमूर्च्छितेन सम्मोहितार्यचरितां न चलेत्त्रिलोक्यां त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गोद्विजद्रुममृगाः पुलकान्यबिभ्रं व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगोप्ता तन्नो निधेहि करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणां। श्रीशुक उवाच इति विक्लवितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयङ्गोऽपिरात्मा रामोऽप्यरीरमत् ताभिः समेताभिरुदारचेष्टितः प्रियेक्षणोत्फुल्लमुखीभिरच्युतः उदारहासद्विजकुन्ददीधितिर्व्यरोचतैणाङ्क इवोडुभिर्वृतः उपगीयमान उद्गायन् वनिताशतयूथपः मालां बिभ्रद्वैजयन्तीं व्यचरन्मण्डयन् वनम् नद्याः पुलिनमाविश्य गोपीभिर्हिमवालुकं रेमे तत्तरलानन्द कुमुदामोदवायुना
बाहुप्रसारपरिरम्भकरालकोरु निविस्तनालभननर्मनखाग्रपातैः श्वेल्यावलोकहसितैर्व्रजसुन्दरेणामुत्तम्भयन् रतिपतिं रमयां चकार। एवं भगवतः कृष्णाल्लब्धमाना महात्मनः आत्मानं मे निरे स्त्रीणां मानिन्योऽभ्यधिकं भुवि। तासां तत्सौभगमदं वीक्ष्यमानं च केशवः प्रशमाय प्रसादाय तत्रैवान्तरधीयत। श्रीमन्नारायण श्रीमन्नारायण श्रीमन्नारायण। अथ द्वितीयः। श्रीशुक उवाच। अन्तर्हिते भगवति सहसैव व्रजाङ्गनाः अतप्यंस्तमचक्षाणाः करुण्य इव यूथपं गत्यानुरागस्मितविभ्रमेक्षितैर्मनोरमालापविहारविभ्रमैः आक्षिप्तचित्तः प्रमदारमापतेस्तास्ता विचेष्टा जगृहुस्तदात्मिकाः गतिस्मितप्रेक्षणभाषणादिषु प्रियाः प्रियस्य प्रतिरूढमूर्तयः असावहं कृत्यबलास्तदात्मिका न्यवेदिषुः कृष्णविहारविभ्रमाः गायन्त्य उच्चैरमुमेव संहता विचिक्युरुन्मत्तकवद्वनाद्वनं पप्रच्छुराकाशवदन्तरं बहिर्भूतेषु शन्तं पुरुषं वनस्पतिं दृष्टो वः कच्चिदश्वत्थप्लक्षन्यग्रोधनो मनः नन्दसूनुर्गतो हृत्वा प्रेमहासावलोकनैः कच्चित्कुरबकाशोकनागपुन्नागचम्पकाः रामानुजो मानिनीनामितो दर्पहरस्मितः कच्चित्तुलसीकल्याणे गोविन्दचरणप्रिये सह त्वालिकुलैर्बिभ्रद्दृष्टस्तेति प्रियोच्युतः मालत्यदर्शी वः कच्चिन्मल्लिके जातियूथिके प्रीतिं वो जनयन् यातः करस्पर्शेन माधवः च्यूतप्रियालपनशासनकोविदारजंवर्कबिल्वबकुलाम्रकदम्बनीपाः येऽन्ये परार्थभवका यमुनोपकूलाः शंसन्तु कृष्णपदवीं रहितात्मनां नः किं ते कृतं क्षितितपो बत केशवाङ्घ्रिस्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासि अप्यङ्घ्रिसम्भव उरुक्रमविक्रमाद् वा आहो वराह वपुषः परिरम्भणेन अप्येण पत्न्युपगतः प्रिययेह गात्रैस्तनवं दृशां सखिषु निर्वृतमच्युतो वः कान्ताङ्गसङ्गकुचकुङ्कुमरञ्जितायाः कुन्दस्रजः कुलपतेरिह वातिगन्धः बाहुं प्रियांस उपधाय गृहीतपद्मो रामानुजस्तुलसिकालिकुलैर्मदान्धैः अन्वीयमान इह वस्तरवः प्रणामं किं वाभिनन्दति चरन् प्रणयावलोकैः पृच्छते मालता बाहुनप्यासृष्टा वनस्पतेः नूनं तत्करजस्पृष्टा बिभ्रत्युत्पुलकाम्यहो इत्युन्मत्तवचो गोप्यः कृष्णान्वेषणकातराः लीला भगवतस्तास्ताह्यनुचक्रुस्तदात्मिकाः कस्याश्चित्पूतनायन्त्याः कृष्णायन्त्यपिबत्स्तनं तोकायित्वा रुदत्यन्यापदाहञ्छकटायतिं दैत्यायित्वा जहाराम्यामेका कृष्णार्भभावनां रिङ्गयामास काप्यङ्घ्रिकर्षन्ति घोषनिश्वनैः कृष्ण रामायिते द्वे तु गोपयन्त्यश्च काश्चन वत्सायतिं हन्ति चान्या तत्रैका तु बकायतिम् आहूय दूरगायद्वत्कृष्णस्तमनुकुर्वतीं वेणुं क्वणन्ति क्रीडन्ति मन्याः शंसन्ति साध्विते कस्याश्चित् स्वभुजं न्यस्य चलन्त्याः पराननु कृष्णोऽहं पश्यत गतिं ललितामिति तन्मनाः मा भैष्टवातवर्षाभ्यां तत्राणं विहितं मया इत्युक्त्वैकेन हस्तेन यतन्त्योन्निदधेऽम्बरम् आरुह्यैकापदाक्रम्य शिरस्याः परां नृप दुष्टा हे गच्छ जातोऽहं खलानां ननु दण्डधृक् तत्रैकोवाच हे गोपा दावाग्निं पश्यतोर्बणं चक्षुंस्यास्वपि दध्वं वो विधास्ये क्षेममञ्जसा
बद्धान्ययास्रजा काचित्तन्वी तत्र उलूखले भीता सुदृक्पिधायास्यं भेजे भीतिविडम्बनम् एवं कृष्णं पृच्छमाना वृन्दावनलतास्तरून् व्यचक्षत वनोद्देशे पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोर्महात्मनः लक्ष्यं ते हि ध्वजाम्भोजवज्राङ्कुशयवादिभिः तैस्तैः पदैस्तत्पदवीमन्वीक्षन्त्योऽग्रतो बलाः वध्वाः पदैः सुपृक्तानि विलोक्यार्ताः समब्रुवन् कस्याः पदानि चैतानि यातायानन्दसूनुना अंसन्यस्तप्रकोष्ठायाः करेणोः करिणा यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो यामनयद्रहः धन्या अहो अमी आल्यो गोविन्दाघ्र्यब्जरेणवः यान् ब्रह्मेशो रमादेवी दधुर्मूर्ध्न्यघनुत्तये तस्या अमूनि नः क्षोभं कुर्वन्तुच्चैः पदानि यत् यैकापहृत्य गोपीनां रहो भुङ्क्तेच्युताधरं न लक्ष्यन्ते पदान्यत्र तस्या नूनं तृणाङ्कुरैः खिद्यत्सुजाताङ्घ्रितलामुन्निन्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधूं गोप्यः पश्यत कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोर्महात्मना अत्र प्रसूना वचयः प्रियार्थे प्रेयसाकृतः प्रपदाक्रमणे एते पश्यता सकले पदे केशप्रसाधनं त्वत्र कामिन्याः कामिनाकृतं तानि चूडयता कान्तामुपविष्टमिह ध्रुवं रेमे तया आत्मरत आत्मा रामोऽप्यखण्डितः कामिनां दर्शयं दैन्यं स्त्रीणां चैव दुरात्मताम् इत्येवं दर्शयन्त्यस्ताश्चेरुर्गोप्यो विचेतसः याङ्गोपी मनयत्कृष्णो विहायाम्याः स्त्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषितां हित्वा गोपीः कामयाना मामसौ भजते प्रियः ततो गत्वा वनोद्देशं दृप्ता केशवमब्रवीत् न पारयेऽहं चलितुं नय मां यत्र ते मनः एवमुक्तः प्रियामाह स्कन्ध आरुह्यतामिति ततश्चान्तर्दधे कृष्णः सावधूरन्वतप्यत हा नाथ रमण प्रेष्ठ क्वासि क्वासि महाभुज दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्वीक्षन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददृशुः प्रियविश्लेषमोहितां दुःखितां सखीं तया कथितमाकर्ण्यमानप्राप्तिं च माधवात् अवमानं च दौरात्म्याद् विस्मयं परमं ययुः ततो विषन्वनं चन्द्रज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य ततो निबभृतुः स्त्रियः तन्मनस्कास्तदालापास्तद्विचेष्टास्तदात्मिकाः तद्गुणानेव गायन्त्यो नात्मागाराणि सस्मरुः पुनः पुलिनमागत्य कालिन्द्याः कृष्णभावनाः समवेता जगुः कृष्णं तदा गमनकाङ्क्षिताः श्रीमन्नारायण श्रीमन्नारायण श्रीमन्नारायण। अथ तृतीयः गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यतां दिक्षुतावकास्त्वयि धृतासवस्त्वां विचिन्वते शरदुदाशये साधुजातसत्सरसिजोदरश्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदनिघ्नतो नेह किं वध विषजलाप्ययाद्व्यालराक्षसाद्वर्षमारुताद्वैद्युतानलात्
वृषमयात्मजाद्विश्वतो भयादृषभते वयं रक्षिता मुहुः न खलु गोपिकानन्दनो भवानखिलदेहिनामन्तरात्मदृक् विखनसार्थितो विश्वगुप्तये सख उदेयिवान् सात्वताङ्कुले विरचिताभयं वृष्णिधुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि धेहि नः श्रीकरग्रहं व्रजजनार्तिहं वीरयोषितां निजजनस्मयध्वंसनस्मित भज सखे भवत्किङ्करिः स्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्शनं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु नः कृन्धिहृच्छयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यति रधरसीधुनाप्याजयस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः प्रहसितं प्रियप्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्तिः चलसि यद्व्रजाच्चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शीलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्तगच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि नः स्मरं वीरयक्षसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेष्वर्पयाधिहं सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरनस्तेधरामृतम् अटति यद्भवानहनिकाननं त्रुटिर्युगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृदृशां पतिसुतान्वयभ्रातृबान्धवानतिविलङ्घ्यतेऽन्त्यच्युतागताः गतिविदस्तवोद्गीतमोहिताः कितवज्योषितः कस्त्यजन्निषि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरः श्रियो वीक्ष्य धामते मुहुरतिस्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजिनहं त्र्यलं विश्वमङ्गलं त्यजमनाक्चनस्त्वस्पृहात्मनां स्वजनहृद्रुजां यं निषूदनं यत्ते सुजातचरणाम्बुरुहंस्तनेषु भीताः शनैः प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यथतेन किंस्वित् कूर्पादिभिर्भ्रमतिभिर्भवदायुषां नः। श्रीमन्नारायण श्रीमन्नारायण श्रीमन्नारायण। अथ चतुर्थः। श्रीशुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः तासामाविरभूच्छौरिः स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान्मन्मथमन्मथः तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलाः उत्तस्थुर्युगपत्सर्वास्तन्वः प्राणमिवागतं काचित्कराम्बुजं शौरैर्जगृहेऽञ्जलिना मुदा काचिद्दधार तद्बाहुमंसे चन्दनरूषितं काचिदञ्जलिना गृह्णात्तन्वी चाम्बूलचर्वितं
एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधात् एका भ्रुकुटिमाबध्य प्रेम संरम्भविह्वला घ्नति वैक्षत्कटाक्षेपैः संदष्टदशनक्षदा अपरां निमिषदृग्भ्यां जुषाणा तन्मुखाम्बुजम् आपीतमपि नातृप्यत् संतस्तच्चरणं यथा तं काचिन्नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसम्प्लुता सर्वास्ताः केशवालोकपरमोत्सवनिर्वृताः जहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जनाः ताभिर्विधूतशोकाभिर्भगवानच्युतोवृतः व्यरोचताधिकं तात पुरुषः शक्तिभिर्यथा ताः समादाय कालिन्द्यां निर्विश्य पुलिनं विभुः विकसत्कुन्दमन्दारसुरभ्यनिलषट्पदं शरच्चन्द्रांशुषं दोहध्वस्तदोषातमः शिवं कृष्णाया हस्ततरलाचितकोमलबालुकं तद्दर्शनाह्लादविधूतहृद्रुजो मनोरथां तं श्रुतयो यथा ययुः स्वैरुत्तरीयैः कुचकुङ्कुमाङ्कितैरचिक्लृपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः चकासगोपी परिषद्गतोर्चितस्त्रैलोक्यलक्ष्मेकपदं वपुर्दधत् सभाजयित्वा तमनङ्गदीपनं सहासलीलक्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्ककृताङ्घ्रिहस्तयोः संस्तुत्य ईषत्कुपिता बभासिरे गोप्य ऊचुः भजतोऽनुभजन्त्येक एक एतद्विपर्ययं नो भयांश्च भजन्त्येक एतन्नो ब्रूहि साधु भोः। श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थैकान्तोद्यमाहिते न तत्र सौहृदं धर्मः स्वार्थार्थं तद्हि नान्यथा भजन्त्यभजतो ये वै करुणाः पितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमाः भजतोऽपि न वै केचिद् भजन्त्यभजतः कुतः आत्मा रामा ह्याप्तकामा अकृतज्ञा गुरुद्रुहः नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीषामनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयाम्यान्निभृतो न वेद एवं मदर्थोज्झितलोकवेदस्वानां हि वो मय्यनुवृत्तये बलाः मया परोक्षं भजतातिरोहितं मा सूयितुं मार्हथ तत्प्रियं प्रियाः न पारयेऽहं निरवद्य संयुजां स्वसाधुकृत्यं विबुधायुषापि वः या मा भजं दुर्जरगेहशृङ्खलाः संवृश्य तद्वः प्रतियातु साधुना। श्रीमन्नारायण श्रीमन्नारायण श्रीमन्नारायण। अथ पंचमः। श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुर्विरहजन्तापं तदङ्गोपचिताशिषः तत्रारभत गोविन्दो रासक्रीडामनुव्रतैः स्त्रीरत्नैरन्वितः प्रीतैरन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन्नभस्तावद् विमानशतसङ्कुलं दिवौकसां सदाराणामोत्सुक्यापहृतात्मनां ततो दुन्दुभयो नेदुर्निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः सहस्त्रीकास्तब्जशोमलं वलयानां नूपुराणां किङ्किणीनां च योषितां सप्रियाणामभूच्छब्दस्तुमुलो रासमण्डले तत्रातिशुशुभेताभिर्भगवान् देवकीसुतः मध्ये मणीनां हैमानां महामरकतो यथा पादं न्यासैर्भुजविधुतिभिः सस्मितैर्भ्रूविलासैर्भग्जन्मभ्यश्चलकुचपटैः कुण्डलैर्गण्डलोलैः
स्विद्यन्मुख्यः कबररशना ग्रन्थयः कृष्णवध्वो गायन्त्यस्तं तडित इव ता मेघचक्रे विरेजुः उच्चैर्जगुरुनृत्यमाना रक्तकण्ठो रतिप्रियाः कृष्णाभिमर्शमुदिता यद्गीतेनेदमावृतं काचित् समं मुकुन्देन स्वरजातिरमिश्रिताः उन्निन्ये पूजिता तेन प्रीयता साधु साध्विति तदेव ध्रुवमुन्निन्ये तस्यै मानं च बह्वदात् काचिद्रासपरिश्रान्ता पार्श्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं श्लथद्वलयमल्लिका तत्रैकांशगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाघ्राय हृष्टरोमाचुचुम्बः कस्याश्चिन्नाट्यविक्षिप्तकुण्डलत्विषमण्डितं गण्डं गण्डे संदधत्या अदात्ताम्बूलचर्वितं नृत्यन्ती गायति काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्ताधात्स्तनयोः शिवं गोप्यो लब्ध्वायुतं कान्तं श्रिय एकान्तवल्लभं गृहीतकण्ठ्यस्तद्दोर्भ्यां गायन्त्यस्तं विजहृरे करणोत्पलालकविटङ्ककपोलघर्म वक्त्रश्रियो वलयनूपुरघोषवाद्यैः गोप्यः समं भगवता न ऋतुः स्वकेशस्रस्तस्रजो भमरगायकरासगोष्ठ्याम् एवं परिष्वङ्गकराभिमर्शस्निग्धे क्षणोद्दामविलासहासैः रेमे रमेशो व्रजसुन्दरीभिर्यथार्भकः स्वप्रतिबिम्बविभ्रमः तदङ्गसङ्गप्रमुदाकुलेन्द्रियाः केशान्दुकूलं कुचपट्टिकां वा नाञ्जः प्रतिव्योढुमलं व्रजस्त्रियो विस्रस्तमालाभरणाः कुरुद्वः कृष्णविक्रीडितं वीक्ष्य मुमुहुः खेचरस्त्रियः कामार्दिताः शशाङ्कश्च सगणो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतीर्गोपयोषितः रेमे स भगवांस्ताभिरात्मा रामोऽपि लीलया तासामतिविहारेण श्रान्तानां वदनानि सह प्रामृजत्करुणः प्रेम्णा शन्तमेनाङ्गपाणिनां गोप्यः स्फुरत्पुरटकुण्डलकुन्तलत्विड्गण्डश्रिया सुधितहासनिरीक्षणेन मानं दधत्यऋषभस्य जगुः कृतानि पुण्यानि तत्कररुहस्पर्शप्रमोदाः ताभिर्युतः श्रममपोहितुमङ्गसङ्ग घृष्टस्रजः सकुचकुङ्कुमरञ्जितायाः गन्धर्वपालिभिरनुद्रुत आविशद्वाः श्रान्तो गजीभीरिभराडिव भिन्नसेतुः सोऽभ्यस्य लं युवतिभिः परिषिच्यमानः प्रेम्ण्यक्षितः प्रहसतिभिरितस्ततोऽङ्ग वैमानिकैः कुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णो पवने जलस्थल प्रसूनगन्धानिलजुष्टदिक्तटे चचारभृङ्गप्रमदागणावृतो यथा मदच्युद्विरदः करेणुभिः एवं शशाङ्कांशु विराजिता निशाः स सत्यकामोऽनुरतावलागणः शिशेव आत्मन्यवरुद्धसौरतः सर्वाः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवानंशेन जगदीश्वरः स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपमाचरद्ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितं किमभिप्राय एतं नः संशयं क्षिन्धि सुव्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्ट ईश्वराणां च साहसं तेजीयसां न दोषाय वह्नेः सर्वभुजो यथा नैतत्समाचरेज्जातु मनसापि ह्यनीश्वरः विनश्यत्याचरन्मोढ्याद्यथा रुद्रोब्धिजं विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत् स्ववचो युक्तं बुद्धिमांस्तत्समाचरेत्
कुशलाचरिते नैषामिह स्वार्थो न विद्यते विपर्ययेण वा नर्थो निरहङ्कारिणां प्रभो किमुताखिलसत्त्वानां तिर्यङ्मर्त्यदिवौकसाम् ईशितुश्चेशितव्यानां कुशलाकुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविधुताखिलकर्मबन्धाः स्वैरं चरन्ति मुनयोऽपि न नह्यमानास्तस्य क्षयात्तवपुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडनेनेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमास्थितः भजते तादृशीः क्रीडा याः श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानाः स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्र उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो यजुर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितोऽनुशृणुयादथ वर्णयेद्यः भक्तिं परां भगवते प्रतिलभ्य कामं हृद्रोगमाश्वपहिनोत्यचिरेण धीरः। श्रीमन्नारायण।